श्रीमान् वेङ्कटनाथार्यः कवितार्किककेसरी वेदान्ताचार्यवर्यो मे सन्निधत्तां सदा हृदि। ஸ்ரீ யாதவாபியுதயம் சுவாமி தேசிகன் அருளி செய்ததாகிய காவியரத்னம் முதல் சர்க்கம், காவிய ஆரம்பம், பூமி பிரார்த்தனை, தேவர்கள் ஸ்துதி, பகவத் தர்சனம், சுவாமி பூமியில் அவதாரம் செய்ய திருவுள்ளம் கொள்ளுதல். வந்தே பிருந்தாவனச்சரம் வல்லவி ஜனவல்லபம் ஜெயந்தி சம்பவம் தாம வைஜயந்தி விபூஷணம். வந்தே பிருந்தாவனச்சரம் வல்லவி ஜனவல்லபம் ஜெயந்தி சம்பவம் தாம வைஜயந்தி விபூஷணம். யத்யேகைக குணப்ராந்தே ஸ்ராந்தா நிகமவந்தினः யதாவத் வர்ணனே தஸ்ய கிமுதான்யே மிதம் பச்சாः. शक्त्या शौरिगतास्वादः स्थाने मन्दधियामपि अमृतं यदि लभ्येत किं न गृह्येत मानवैः. वसुधा श्रोत्रजे तस्मिन् व्यासे च हृदयस्थिते अन्येऽपि कवयः कामं बभूवुर् अनपत्रपाः. स कविः कथ्यते स्रष्टा रमते यत्र भारती रसभावगुणीभूतैर् अलङ्कारैर्गुणोदयैः. तथात्वे नूतनं सर्वम् आयत्यां च पुरातनं न दोषायैतत् उभयं न गुणाय च कल्पते. प्रवृत्ताम् अनघे मार्गे प्रमाद्यन्तीम् अपि क्वचित् न वाचम् अवमन्यन्ते नर्तकीम् इव भावुकाः. विहाय तदहं व्रीडां व्यासभेदार्णवामृतं वक्ष्ये विबुध जीवातुं वसुधेवसुतोदयम्. क्रीडातूलिकया स्वस्मिन् कृपारूषितया स्वयं एको विश्वमिदं चित्रं विभु श्रीमान् अजीजनत्. जगत् आह्लादनो जज्ञे मनसस्तस्य चन्द्रमाः परिपालयितव्येषु प्रसाद इव मूर्तिमान्. यत् अपत्य समुद्भूतः पुण्यकीर्तिर्पुरूरवाः सताम् आहितवन्नीनां विहारस्ते यतां ययौ. समवर्धत तद्वंशः उपर्युपरि पर्वभिः यक्षो मुक्ताफलैर्यस्य दिशो दश विभूषिताः. बभूव नहुषस्तस्मिन् ऐरावत इवाम्बुधौ यमिन्द्रविगमे देवाः पदे तस्य न्यवीविशत्. नरेन्द्रा पृथिवी चक्रे नाम चिह्नैरलङ्कृताः जङ्गमास्तस्य वीरस्य जयस्तम्भा इवाभवन्. शक्तिरप्रदिघा तस्य सात्रवैरपि तुष्टुवे यतावत् साधकस्येव यावत् अर्था सरस्वती. वीरो रस इवोत्साहात् नहुषात् अभ्यजायत ययातिर्नाम येनैन्द्रम् अर्थासनमधिष्ठितम्. विशाल विपुलोत्तुङ्गे यद्बाहुर्शिखरान्तरे आसीत् वीरश्रिया सार्धं भूमिर्अर्धासने स्थिता. निर्देशं तस्य राजानः न शेकुरतिवर्तितुम् प्राप्तस्वपरनिर्वाहं प्रमाणमिव वादिनः. तटाकमिव ता पार्थाः तमिन्द्रम् इव निर्जराः भावा इव रसम्भव्याः पार्थिवा पर्युपासत. यतुर्नाम ततो जज्ञे यत्सन्तति समुद्भवैः। समानघननालेख्ये निस्समानैर्निषद्यते। देहीति वदतां प्रायः प्रसीदन् प्रत्युवाच सः। ललितध्वनिभिर्लक्ष्मी लीलाकमलषट्पदैः। स च वृत्तविहीनस्य न विद्यां बह्वमन्यत। न हि शुद्धेति गृह्येत चतुर्थी चन्द्रचन्द्रिका। अपुनः प्रार्थनीयस्य प्रार्थिताधिकदायिनः। अर्थिनः प्रथमे तस्य चरमान् पर्यपूरयन्। शराणां शात्रवानां च सन्धानेन महौजसः। तस्य निर्धूतलक्ष्येण द्विक्वचित् नाप्यभूयत। युक्तदण्डम् अमित्राणां कृतान्तं समवर्तिनं। दक्षिणं लोकपालं तम् अमन्यन्त दिवौकसः। यशः प्रसूनसुरभिर्यदुसन्तानपादपः। बभूव विबुधप्रीत्यै बहुशाकक्षमातले। वंशे समभवत्तस्य वसुदेव क्षितीश्वरः। जनकप्राग्भवे योऽभूत् देवदानवयूतयोः। आनकानां च दिव्यानां दुन्दुभीनां च निस्वनैः। सहजातं यमाशक्युः आज्ञया नगदुन्दुभिम्। तेन निर्मलसत्त्वेन विनिवृत्तरजस्तमाः। जगति शान्तमोहेव धर्मोच्छ्वासवती बभौ। स विष्णुरिव लोकानां तपनस्तेजसामिव। समुद्र इव रत्नानां सताम् एकाश्रयो भवत्। प्रख्यात विभवे पत्न्यौ तस्य पूर्वं प्रजापतेः। रोहिणी देवकी रूपे मनुष्यत्वे बभूवतुः। अक्षुत्रगतिशालिन्योः तयोरन्योन्यशक्तयोः। ऐकरस्यम् अभूत्पत्या गङ्गा यमुनयोरिव। सताभ्यामनुरूपाभ्यां समतुष्यत् समेयिवान्। व्यक्तिहेतुरभूतेन सपर्यङ्गस्य शार्ङ्गिणः। अलिप्सतन साम्राज्यं सोऽर्थकामपराङ्मुखः। यदृच्छागतम् ऐश्वर्यम् आनृण्यरुचिरन्वभूत्। कयाचित् अशरीरिण्या वाचा व्यवसितायतिः। देवकीं वसुदेवं च कंसकाराम् अयोजयत्। स कालातिबलः कंसः कालनेमिरनेहसा। सर्वदैतेयसत्त्वानां समाहार इवोदितः। एतस्मिन् अन्तरे देवी मेरुमध्यम् उपेयुषः। प्रजापतिमुखान् देवान् प्राह सागरमेखला। विदितं भवतां देवाः विश्वरूपेण विष्णुना। महीयान् धर्मशीलेषु भारो यत्तन्निवेशितः। अधर्मनिघ्नैरधुना धर्मसेतुविभेदकैः। असङ्ख्यैरद्भुतैस्तुङ्गैः क्रम्ये राक्षसपर्वतैः। अत आलोचित जगद्दितैः सुरगणैः स्वयं। न पतामि न भिद्ये च यथाहं क्रियतां तथा। इति ते भूतधारिण्या निसृष्टात्तादिवौकसः। अविदुस्तत्प्रियस्यैव तद्भारहरणं क्षमम्। पुरस्कृत्य जगद्धात्रीं मनसोऽपि पुरःसराः। दुग्धोदधिशयं देवं दूरमेध्याभितुष्टुवुः। त्रिवेदी मध्यदीप्ताय त्रिधाम्ने पञ्चहेतये। वरदाय नमस्तुभ्यं बाह्यान्तरहविर्भुजे। अनन्याधीनमहिमा स्वाधीनपरवैभवः। दयाधीनविहारस्त्वं प्रणतान् परिपाहिनः। स भवान् गुणरत्नौघैः दीप्यमानो दयाम्बुधिः। तनोति व्यूहनिवहैर्तरङ्गैरिव தாண்டவம். இதுல தனோதி வியூக நிவகைக்கு பதிலா தனோதி வியூக விபவைர் அப்படிங்கிற பாடபேதமும் இருக்கு. त्वदेक व्यञ्जितैर् आधौ त्वदन्येष्वनिदं परैः निगमैर् अनिगम्यं त्वां कः परिच्छेत्तुम् अर्हति। अमितस्य महिम्नस्ते प्रयातुं पारमिच्छताम् विदता वेदबान्धानां यत्र सायं गृहा गतिः। नम्यस्य नमतः क्षुद्रान् वरदस्य वरार्तिनः पुत्रैर्पितृमतः क्रीडा कथं ते केन वर्ण्यते। नटवद्भूमिकाभेदैः नादद्दिव्यन् पृथग्विधैः पुंसामनन्यभावानां पुष्णासि रसम् अद्भुतम्। ब्रह्मादिस्तम्भपर्यन्त विचित्राङ्कुरशालिनां सलिलं कर्मकन्धानां क्रीडैव तव केवलम्। कवितार्किकसिंहाय कल्याणगुणशालिने श्रीमते वेङ्कटेशाय वेदान्त गुरवे नमः। श्रीमते निगमान्त महादेशिकाय नमः।